वागीशाद्यासु मनसः सर्वार्थानामुपक्रमे यन्नत्वा कृतकृत्या स्युस्तं नमामि गजाननम् नमस्काराः धैर्यपद्धतौ तृतीयः श्लोकः अद्य अत्रापि पुनः धृतिमतः पुरुषस्य लक्षणानि उच्यन्ते सः कथं प्रवर्तयति तस्य चेष्टा कथं भवति इति उच्यते कार्यसाधने प्रवृत्तः कोऽपि धृतिमान् पुरुषः कथं सुखदुःखयोः समानं मूल्यं ददाति सुखदुःखयोः मध्ये तस्य भेदः एव न भवति

पृथ्वीशय्यः क्वचिदपि च पर्यङ्कशयनः क्वचिच्छाकाहारः क्वचिदपि च शाल्योदनरुचिः क्वचित् कण्ठाधारी क्वचिदपि च दिव्याम्बरधरो मनस्वीकार्यार्थी न गणयति दुःखम् न च सुखम् पुनः क्वचित् पृथ्वीशय्यः क्वचिदपि च पर्यङ्कशयनः क्वचिच्छाकाहारः क्वचिदपि च शाल्योदनरुचिहि!!! क्वचित् कण्ठाधारी क्वचिदपि च दिव्याम्बरधरो मनस्वीकार्यार्थी न गणयति दुःखम् न च सुखम् पदच्छेदम् कुर्मः क्वचित् पृथ्वीशय्यः क्वचित् अपि च पर्यङ्कशयनः क्वचित् शाक आहारः क्वचित् कन्थाधारी क्वचित् अपि च दिव्य अम्बरधरः मनस्वी कार्यार्थी न गणयति दुःखं न च सुखं छेदः भावं पश्यामः कार्यार्थी मनस्वी कार्यसाधने रतः मनस्वी धृतिमान पुरुषः कथं प्रवर्तयति क्वचित् पृथ्वीशय्यः कुत्रचित् देशे अथवा कदाचित् काले पृथ्वीशययः पृथ्वीयां शयनं करोति तादृशः तादृशी परिस्थितिः आयाति चेत् यदा पृथ्वीयामेव शयनं पॉसिबल भवति तादृशे समये अहं पृथ्वीयां न शयनं करोमि

तादृशेन सुखेनापि तस्य मनसि पुनः चलनं नायाति सः कार्ये एव लग्नः भवति कदाचित् अस्माभिः दुःखेन अस्माकं मनसि यत् दार्ढ्यं वर्तते तस्मिन् परिवर्तनम् आयाति अथवा सुखेन वयम् सर्वे मुग्धाः भवेम किल परन्तु अयम् पुरुषः यः मनस्वी भवति यस्य मनसि धृति ही वर्तते सह दुखेनापि न भारम प्राप्नोति सुखेनापि मोहम सुखेन मोहमपि न प्राप्नोति तेन मनसि सदैव धृति ही एव वर्तते इत्येव श्लोकस्यास्य भावः పృథివ్యామపి శయనం కరోతి పర్యంకే అపి శయనం కరోతి తేన తస్య భేద నా త్ర తస్య మనసి భేద నాయాతి క్వచిత్ శాకాహారి అపి చ క్వచిత్ శాల్యోదన రుచి నీరసం శాకమపి ఖాదతి షడ్రసోపేతం శాల్యోదనమపి శాల్యన్నమపి ఖాదతి కాలానుసారం పరివర్తయత్ కాలానుసారమ్ అడ్జస్ట్ కరోతి భావ క్వచిత్ శాకమేవ అస్తి అహం ఇదనీ వనే అస్ అనే శాళ్యోదన శాళ్యోదనం అపేక్ష కదా శాళ్యోదనం అనే శాకమే లబ్ధుం శక్యే శాకం ఖాదామి తన మమ్ కిమీ ම කිීද්‍රශී කිය බාධානායාතිකිල තස්මාතු ම් ශාකාහාරී භවාමී, ශාකම් කාදාමී තෙවචින්තය වචත ශාකාහාරී අපිචක් වචත ශල්ල්‍යියෝධන රචිහි ශද්්‍ර සෝපේතම් ශාල්්‍යෙන්නම අපි කාදත්යවා. පේනපී තස්්‍යෙමනසී මෝහහානායාති. म, म, मया सदैव शाल्योदनमेव खादनीयम् एतादृश एतादृशी रुचिः न लभ्यते चेत् अहम् आहारं त्यजामि ते एवं रूपेण कदापि न चिन्तयति शाल्योदनरुचिः भवति क्वचित् कन्थाधारि अपि च क्वचित् दिव्याम्बरधरः क्वचित् कन्थाधारि जीर्णं वस्त्रं धारयति जीर्णवस्त्रधारणेऽपि अ सः लज्जादिकं नानुभवति कंथाम धारयति दिव्याम्बरधरोपि भवति क्वचित् दिव्याम्बरधरः दिव्यं वस्त्रमपि धारयति एवम् सन्न सः न दुःखं गणयति न च सुखं दुःखं न गणयति दुःखं न कलयति न सुखमपि कलयति सुखदुःखयोः समानं मूल्यं ददाति तस्य दृष्टिः तादृशी भवति यतो हि मध्ये मध्ये परिस्थितौ यत् परिवर्तनम् आयाति तस्मिन् परिवर्तने तस्य दृष्टिः नास्ति तस्य दृष्टिस्तु कार्ये एव लग्ना भवति तस्मात् कार्यसाधनार्थम् यत्किमपि अपेक्षते तत्सर्वम् अहम् कर्तुं शक्नोमि तत्सर्वमपि अहम् येन केनापि प्रकारेण करोम्येव मध्ये सुखम् वा माम लोभयि तुम आयातु दुखम् वा माम पीडयि तुम आयातु अहम् ममा मनसि कार्ये या आ, कार्ये साधने या धृति मम वर्तते तस्याम् धृतौ यथा किञ्चिदपि परिवर्तनं न भवेत् तथैव अहम् प्रवर्तनं करोमि इति सः निश्चितार्थात् धीराः न विरमन्ति इत्यस्माभिः पूर्वम् खलु तदेव अत्र पुनः बोध्यते निश्चितार्थात् अहम् विरतः न भवामि एव चिन्तयति

धरतीति धरः धरती दिव्याम्बरं दिव्याम्बरस्य धरः दिव्याम्बरधरः एवमेव पृथ्वी शय्यः अत्र विग्रहः कथम् भवति पृथ्वी शय्या यस्य सः भवति पृथ्वी शय्यः इति अस्तु विरमामि धन्यवाद